श्रीगुरुभ्यो नमः। हरि ओम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतान् शृण्वन्नोतिभिस्सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवते धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति अधिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाग्नेहं विश्वात्मानं परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्याताध्यानं नारायणः परः यश्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मघोषप्रदेहाशुगुं हृदयं चाप्यतामुखम् अधोनिश्चापि तस्यान्तेनाभ्यामुपरि तिष्ठते कालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाविष्टुलं भक्त्याघोषसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मम् तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्थिर्विश्वतो मुखः सोऽग्रभग्वभजन्तिष्ठन्नाहारमजरः कविः हिर्यघोर्तुमदश्यायीरश्मयस्तस्य सन्तता सन्धापयतु स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीरतो यदमध्यस्था विद्युल्लेखे भवाश्वरः देवारशूकवत्तन्वे पीताभा आस्वत्यणूपमा तस्या आशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरि सेन्द्र श्रोक्षर परमेश्वराढ ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेथं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो वृत्वा प्रत्यतिष्ठद्दशाङ्गुलम् पुरुषये वेदगुं सर्वं यद्भूतं यश्च भव्यम् उदामृतत्वस्येषानः यदन्येनातिरोहति एतावानस्य महिमा अतो ज्यायागश्च पौरुषः आदोऽस्य विश्वभूतानि कृपादस्यामृतं दिवे कृपाधूर्तौ दह्येत् पुरुषः आदोऽस्येहाद्भवात् पुनः तदो विश्वं विक्रामत् शासनानशनेऽभि तस्मात् विराड जायत विराजो अधिपूरुषः सजाधोऽत्यरिश्चथ पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्भतः वसन्तो अस्यासीदाद्यम् ग्रीष्महित्मः शरद्दविः सप्तास्यासन् परितयः त्रिशब्दः समितकृताः देवायत्यज्ञन्दन्वाना अभग्नन् पुरुषं दशम् तं यज्ञं बर्हिषे प्रौक्षन् पुरुषं जातमकृतः येन देवा अयजन्ता साध्यार्षयश्च ये तस्मादिज्ञात् सर्वौदः ऋषः सावाणि जग्धिरे
छन्दागुंसिदग्जुरे तस्मादजायत तस्मादश्वा अजायन्त एकेशो भयादतः तावोहजग्जुरे तस्माद्ध्याता अजावयः यत्पुरुषं व्यततुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु ताभूरुबाधा उच्छयत् ब्राह्मणोऽस्य मुखमासेत् बाहुराजन्यकृतः ऊरुतस्य त्वैश्च अभ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः दक्षो सूर्यो अजायत महादेन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्याम् आसीदन्तरिक्षं शीष्णौद्यौ समवर्तत अभ्याम् भूमिर्दिशस्तोत्रात् तथा लोकागं न कल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन यदास्ते आदा पुरस्ताद्यमुदाधारा अक्रप्रविद्वान् प्रतिसत्यतस्रजः त्वमेवं विद्वान्नमृत इह भवति अन्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः ओं नमो नारायणाय अभ्यः सम्भूत पृथिव्यैरसा आक्ष विश्वकर्मणः समवर्तथादि तस्य त्वष्टा विदधद्रूपमेधि तत्पुरुषस्य विश्वमाचारमग्रेः वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान्नमृत इह भवति अन्यः पन्था विद्यते नाय प्रजापतिश्चर्तिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् नरेर्थेनां पदमिच्छन्ति भेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुषं ब्राह्मं जनयन्तः देवा अग्रे तद्ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा अधन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याख्यम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणां तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदे दैवीर्स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं षण्णो अस्तु ध्रुपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै हरि ओम प्रथम भजू मैं गणपति साई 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 जय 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 साई बुद्धि प्रदायक हे गणनायक बुद्धि प्रदायक हे गणनायक गणपति साई हे सुखदायक
गणपति साई सुखदाई जय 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 साई बोलो जय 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 साई प्रथम भजू मैं गणपति साई साक्षात परब्रह्म साई गुरुवंदना सत्य साई साक्षात परब्रह्म साई गुरुवंदना सत्य साई गुरु पदरंजन गुरु परमेशा गुरु ब्रह्मा गुरु विष्णु महेशा गुरु साई अतिपुरीशा साई महेशा साई महेशा परब्रह्म साई गुरुवंदना सत्य साई जय मा जय जय दया करो साई मां
रघुवर राम सीता राम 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 रघुवर राम सीता राम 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 रघुवर राम सीता राम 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 रघुवर राम
राम सीता राम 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 भजन करो मनवा गोविंद हरे भजन करो मनवा गोविंद हरे गोविंद मुरारी गोपाल मुरारी भजन करो मनवा गोविंद हरे सत्यं ज्ञानमनन्तं ब्रह्म सत्यं ज्ञानमनन्तं ब्रह्म सत्यं ज्ञानमनन्तं
भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शान्ति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की।